అందరికీ నమస్కారం. నా పేరు తనుష్. నేను ఈరోజు మీకు ఒక విషయం చెప్పబోతున్నాను. అదేంటంటే నేను భగవద్గీత పాంచజన్యం అకాడమీ ద్వారా నేర్చుకుంటున్నాను. చాలామంది నన్ను అడిగారు ఎక్కడ నేర్చుకుంటున్నావని. వాళ్ళ కోసం ఈ వీడియో చేస్తున్నాము. అకాడమీ లింక్ ఇంకా డీటెయిల్స్ కింద డిస్క్రిప్షన్లో ఇస్తున్నాము. నేను ఈరోజు భగవద్గీతలో 2వ అధ్యాయం సాంఖ్యయోగం చెప్పబోతున్నాను. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ ద్వితీయోऽధ్యాయः సాంఖ్యయోగः. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం నిశీతంతమిదం వాక్యం ఉవాచ మధుసూదనः. శ్రీభగవానువాచ కుతస్త్వాకస్మలమిదం విచమే సముపస్థితం అనార్యచుష్టమస్మరణ్యం అకీర్తికరమర్జున క్లైబ్యం ఆస్మకమః పార్థ నైతత్వయ్యుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం తిక్తోత్తిష్ఠ పరంతప. अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजाधावरिसूदन कुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्मपीह लोके हत्वार्थकामान् तु कुरूनियैव पुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयः हित्वा जेमयति वानो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः श्रेयस्यान्निश्चितं ब्रूहितन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममा पुनर्याति यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नं वृद्धं राज्यं सुराणामपि चाधिपत्यम्. संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः. तमुवाचो ऋषिकेशः प्रसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तुमिदं वचः. श्रीभगवानुवाच अशोच्यानन्वशोच्य त्वं प्रज्ञावादांश भाषसे गता सूनगतासूंश्चानानुशोचन्ति पण्डिताः न त्वेवाहं चातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत. यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अनाचिनो प्रमेयस्य तस्माद्युध्यस्व भारत. य एनं वेत्ति हन्तारं यश्चैनं मन्यते हितम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यश्शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनं च मव्यं कथं स पुरुषः पार्था कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्नन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेते अन्त्यापः न शोषयति मारुतः अच्छिद्योऽयमदाह्योऽयम् अक्लेद्योशोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्मैनं नानुशोचितुमर्हसि. अथ चैनं नित्यजातं नित्यं वा मन्यसे अमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि. जातस्य हि ध्रुवं मृत्युः ध्रुवं जन्ममृतस्य च तस्मात् परिहार्येऽर्थे न त्वं शोचितुमर्हसि. अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना. आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेदन चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि. स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि. धर्म्यातीर्थात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्था लभन्ते युद्धमीदृशम्. अथ चेत् त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि.
कीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययं सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादो कर्तुं मन्स्यन्ते त्वां महारथाः येषं च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं निधिम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते भेदा साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो या पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रतिवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते मातो भयात् व्यवसायात्मिका बुद्धिः एतेह कुरुनन्दना बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनां यामे मां पुष्पितां वाचं प्रवदन्ति विपश्चिताः यामे मां पुष्पितां वाचं प्रवदन्ति विवर्षिताः वेदवातरताः पार्थानां यदस्तीति वादिनः कामत्मानस्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया पौर्तचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदः नित्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थ उत्पानि सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्थे मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरे न ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन् विच्छ कर्मणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसुखविश्लिलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविने मुक्ताः पदं गच्छन्त्यनामयं व्यवसा यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यसि तथा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशवास्थितथे किं प्रभाषेत किमासीत प्रचेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थं नौगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्ततोच्यते दुःखेष्वनुद्विग्नाः सुखेषु विगतस्पृहः दुःखेष्वनुद्विग्नाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मोऽङ्गानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं सोऽप्यस्य परं दृष्ट्वा निवर्तते यततोह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रतिपन्ना तानि सर्वाणि संयम्य आसीत् मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषु उपजायते सङ्गः सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेय आत्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न च भावयतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि जडतां यन्मनो न विधीयते ततस्य हरति प्रज्ञा वायुर्नावमिवाम्भसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तत्त्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः नन्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थानैनां प्राप्ति विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणं रुच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः मम థ్యాంక్ యూ మిస్టేక్స్ పడ్డాయి 42 రిపీట్ తీసుకున్నాం 42 శ్లోక
యామి మాం పుష్పితాం వాచం. Yes, ma'am. ఒకటి 52 ఒకసారి చెప్పు. 52 యదా యదా దేమో యదా తే మోహకలేయం బుద్ధిర్వ్యతితరిష్యతి తదా గంతాచ నిర్వేదం శ్రోతవ్యస్య శ్రుతస్య చ. సి లాగా వినిపించింది. బుద్ధిర్వ్యతితరిష్య సి లాగా వినిపించింది. అదొకటి. అలానే 53 రిపీట్ తీసుకున్నాం. 56 దుఃఖేషు అది కూడా కొంచెం అనుద్విగ్నమనః కన్ఫ్యూజ్ అయ్యి సుఖేషు అంతే విగతస్పృహः. తప్ప ఇంకా గుడ్ మెమో చాలా బాగా చెప్పావు. పెద్ద చాప్టర్ ఎక్కడ ఆగలేదు. స్పీడ్ అయితే ఎక్కడ తగ్గనే లేదు నీకు. ఎప్పుడు చెప్పినట్టే చెప్పావు. వెరీ గుడ్. కీప్ ఇట్ అప్. మ్యామ్ కొన్ని శ్లోకాలు అయితే కొంచెం క్లియర్గా అనిపించలేదు అని అనిపించింది, అందుకే మళ్ళీ ఒకసారి చెప్పండి కొంచెం స్లోగా చేసి. రిపీట్ తీసుకున్నావు కదా. ఓకే. Yes, ma'am. పెద్ద ఇంకా చాప్టర్ కొన్ని కదా. శ్లోకాలు అయితే కొంచెం wrong పెద్ద వచ్చాయి. చాప్టర్ కదా. కొంచెం కన్ఫ్యూజ్ అయినట్టుగా అనిపించింది, కానీ చాలా బాగా చెప్పావు. అక్కడక్కడ అవి కొంచెం చూసుకుంటే సరిపోతుంది. ఓకే. ఓకే జై గురుదత్త. చేయకూడదు. Recording stopped. Thank you. బాగా చెప్పావు ధనుష్, బాగా చెప్పావు. మిస్టేక్స్ ఫస్ట్ చాప్టర్ నేను రికార్డ్ చేయడం, అందులో నాకు వెంటనే చెప్పి వెంటనే జాయిన్ అయిపోయి చెప్పేసాడు. కొంచెం పెద్ద చాప్టర్ కదా, ఎక్కడ ఆగలేదు. ఫాస్ట్ గా చెప్పేటప్పటికి కొంచెం తను స్ట్రెస్ గా ఫీల్ అవుతున్నాడు. లాస్ట్ లో ఎండింగ్ వచ్చే లోపు కొంచెం అలసిపోతున్నట్టుగా అనిపించింది. ఆ ఫాస్ట్నెస్ మీద కూడా కాస్త బ్రీతింగ్ ప్రాబ్లం లాగా బ్రీతింగ్ ప్రాబ్లం అదైతే అసలు లేదు. బ్రీతింగ్ ప్రాబ్లం అంటే ఎవరైనా కంటిన్యూగా చెప్తే కొంచెం అలా తీసుకుంటారు కదా బ్రీత్. కొంచెం స్లో చేయొచ్చు. నువ్వు ఇంకా అలా ఫాస్ట్ అలవాటు అయిపోయిందేమో. కంట్రోల్ చేస్తుంటారు వాళ్ళమ్మ. గుడ్, వెరీ గుడ్, బాగా చెప్పావు. నా ఫస్ట్ రికార్డింగ్ నీతోనే. ఓకే. అందుకే ఈ మామ ఎవరో అర్థమవుతుంది. చాప్టర్ టెస్ట్ అన్ని మేడమే తీసుకుంటారు. ధనుష్ సుధా మేడం కాకుండా చిత్రరంజని మేడం, ఈ మేడమే తీసుకుంటారు మనకి చాప్టర్ టెస్ట్. ఓకేనా? అమ్మ ఏం చేసావు? ఫస్ట్ తోనే ఈ రోజే స్టార్ట్ ఇంకా. ఓకే ఓకే అండి. ఓకే, స్టార్ట్. థ్యాంక్ యూ. చేయకూడదు.